ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गजगजगणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं कुरुगुरु स्वाहा। ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं
नारसुरवंजं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ॐ गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदरसरं नारसुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं
रम्यां सुखासुमदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासुमदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासुमदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासुमदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासुमदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरः स्वाहा
ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారసురవంజం గణైః సేవితం రాజ్యం భోగ్యం గణకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారసురవంజం గణైః సేవితం రాజ్యం భోగ్యం గణకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారాసురభంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారాసురభంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారాసురభంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారాసురభంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారసురవంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారసురవంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారాసురవంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారాసురవంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారాసురవంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం లక్ష్మీం కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారాసురవంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారసురభంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారసురభంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారాసురవంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారసురవంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారసురవంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారసురవంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారసురభంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ లక్ష్మీ కుబేరమంత్ర సిద్ధిం గురు స్వాహా ఓం దేవం బాలగజాననం ధనం దే దీప్యమానం బలం నాదం రాజసుదర్శనం నారాసురభంజం గణైః సేవితం రాజ్యం భోగ్యం కనకస్వర్ణమణియం రమ్యాం సుఖాసంపదాం ఓం గణేశాయ వరప్రదాయ
लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं नारासुरवञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दैत्यमानं बलं नादं राजसुतरसनं
नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं नारासुरभञ्जं गणैः सेवितं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासम्पदां गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरुः स्वाहा ओं देवं बालगजाननं वं धनं देदीप्यमानं बलं नादं राजसुदर्शनं
नरसुरवंजम गणैः सेवितुं राज्यं भोग्यं गणकस्वर्णमणिजं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नाथं राजसुदर्शनं नरसुरवंजं गणैः सेवितुं राज्यं भोग्यं गणकस्वर्णमणिजं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नाथं राजसुदर्शनं नरसुरभञ्जं गणैः सेवितुं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नाथं राजसुदर्शनं नरसुरभञ्जं गणैः सेवितुं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नाथं राजसुदर्शनं नरसुरभञ्जं गणैः सेवितुं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नाथं राजसुदर्शनं नरसुरभञ्जं गणैः सेवितुं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नाथं राजसुदर्शनं नरसुरभञ्जं गणैः सेवितुं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा ओं देवं बालगजाननं धनं दे दीप्यमानं बलं नाथं राजसुदर्शनं नरसुरभञ्जं गणैः सेवितुं राज्यं भोग्यं कनकस्वर्णमणिमयं रम्यां सुखासंपदां ओं गणेशाय वरप्रदाय लक्ष्मी कुबेरमन्त्रसिद्धिं गुरुगुरु स्वाहा।